शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्न उपशान्तये। प्राणानायम्या ममोपात्त समस्त दुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थं करिष्यमाणस्य कर्मणः अविघ्नेन परिसमाप्त्यर्थम् आदौ महागणपतिपूजां करिष्ये। अप उपस्पृश्य आब्रह्मलोकात् आशेषात् आलोकालोकपर्वतात् ये वसन्ति द्विजादेवाः तेभ्यो नित्यं नमो नमः। आसनपूजा। आसनमन्त्रस्य पृथिव्या मेरुपृष्ठर्षिः सुतलं छन्दः श्रीकूर्मो देवता। पृथ्वीत्वया धृता लोका देवि त्वं विष्णुना धृता त्वं च धारय मां देवी पवित्रं कुरु चासनम्। घण्टापूजा। आगमार्थं तु देवानां गमनार्थं तु रक्षसां घण्टारवं करोम्यादौ देवताह्वानलाञ्छनम्। विघ्नेश्वरपूजा। ॐ गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। अस्मिन् हरिद्राबिम्बे महागणपतिं ध्यायामि आवाहयामि आसनं समर्पयामि अर्घ्यं समर्पयामि पाद्यं समर्पयामि आचमनीयं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि गन्धान् धारयामि पुष्पमालां समर्पयामि पुष्पैः पूजयामि। ॐ सुमुखाय नमः। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ गजकर्णकाय नमः। ॐ लम्बोदराय नमः। ॐ विकटाय नमः। ॐ विघ्नराजाय नमः। ॐ विनायकाय नमः। ॐ धूमकेतवे नमः। ॐ गणाध्यक्षाय नमः। ॐ फालचन्द्राय नमः। ॐ गजाननाय नमः। ॐ वक्रतुण्डाय नमः। ॐ शूर्पकर्णाय नमः। ॐ हेरम्बाय नमः। ॐ स्कन्धपूर्वजाय नमः। हरिद्रामः।